श्रीलक्ष्मीनारायणस्तोत्रम्। चक्रं विद्यावरघटगदा दर्पणं पद्मयुग्मं दोर्भिर्बिभ्रत्सुरुचिरतनुं मेघविद्युन्निभाभं गाढोत्कण्ठं विवशमनिशं पुण्डरीकाक्षलक्ष्म्योः एकीभूतं वपुरवतु वः पीतकौशेयकान्तं शङ्खचक्रगदा पद्मा कुम्भादर्शाब्जपुस्तकं बिभ्रतं मेघचपला वर्णं लक्ष्मीहरिं भजे। विद्युत्प्रभाश्लिष्टघनोपमानौ शुद्धाशये बिम्बितसुप्रकाशौ चित्ते चिदाभौ कलयामि लक्ष्मी नारायणौ सत्त्वगुणप्रधानौ। लोकोद्भवस्थे मलयेश्वराभ्यां शोकोरुदेन स्थितिनाशकाभ्यां नित्यं युवाभ्यां नतिरस्तु लक्ष्मी नारायणाभ्यां जगतः पितृमाभ्यां सम्पत्सुखानन्दविधायकाभ्यां भक्तावनानारतदीक्षिताभ्यां नित्यं युवाभ्यां नतिरस्तु लक्ष्मी नारायणाभ्यां जगतः पितृमाभ्यां। दृष्टोपकारे गुरुतां च पञ्च विंशावतारान् सरसं दधद्भ्यां नित्यं युवाभ्यां नतिरस्तु लक्ष्मी नारायणाभ्यां जगतः पितृमाभ्यां। क्षीराम्बुराश्यादिविराड्भवाभ्यां नारं सदा पालयितुं पराभ्यां नित्यं युवाभ्यां नतिरस्तु लक्ष्मी नारायणाभ्यां जगतः पितृमाभ्यां। दारिद्र्यदुःखस्थितिदारकाभ्यां दययैव दूरीकृतदुर्गतिभ्यां नित्यं युवाभ्यां नतिरस्तु लक्ष्मी नारायणाभ्यां जगतः पितृमाभ्यां। भक्तव्रजाघोगविदारकाभ्यां स्वीयाशयोद्धूतरजस्तमोभ्यां नित्यं युवाभ्यां नतिरस्तु लक्ष्मी नारायणाभ्यां जगतः पितृमाभ्यां। रक्तोत्पलाभाभवपुरधराभ्यां पद्मारिशङ्खाब्जगदाधराभ्यां नित्यं युवाभ्यां नतिरस्तु लक्ष्मी नारायणाभ्यां जगतः पितृमाभ्यां। अङ्घ्रिद्वयाभ्यर्चककल्पकाभ्यां मोक्षप्रदप्राक्तनदम्पतीभ्यां नित्यं युवाभ्यां नतिरस्तु लक्ष्मी नारायणाभ्यां जगतः पितृमाभ्याम्। इदं तु यः पठे स्तोत्रं लक्ष्मीनारायणाष्टकम् ऐहिकामुष्मिकसुखं भुक्त्वा स लभते मृतम्। चक्रं विद्यावरघटगदा दर्पणं पद्मयुग्मं दोर्भिर्बिभ्रत्सुरुचिरतनुं मेघविद्युन्निभाभं गाढोत्कण्ठं विवशमनिशं पुण्डरीकाक्षलक्ष्म्योः एकीभूतं वपुरवतु वः पीतकौशेयकान्तं शङ्खचक्रगदा पद्मा कुम्भादर्शाब्जपुस्तकं बिभ्रतं मेघचपला वर्णं लक्ष्मीहरिं भजे। विद्युत्प्रभाश्लिष्टघनोपमानौ शुद्धाशये बिम्बितसुप्रकाशौ चित्ते चिदाभौ कलयामि लक्ष्मी नारायणौ सत्त्वगुणप्रधानौ। लोकोद्भवस्थे मलयेश्वराभ्यां शोकोरुदेन स्थितिनाशकाभ्यां नित्यं युवाभ्यां नतिरस्तु लक्ष्मी नारायणाभ्यां जगतः पितृमाभ्यां। सम्पत्सुखानन्दविधायकाभ्यां भक्तावनानारतदीक्षिताभ्यां नित्यं युवाभ्यां नतिरस्तु लक्ष्मी नारायणाभ्यां जगतः पितृमाभ्यां। दृष्टोपकारे गुरुतां च पञ्च विंशावतारान् सरसं दधद्भ्यां नित्यं युवाभ्यां नतिरस्तु लक्ष्मी नारायणाभ्यां जगतः पितृमाभ्यां। क्षीराम्बुराश्यादिविराड्भवाभ्यां नारं सदा पालयितुं पराभ्यां नित्यं युवाभ्यां नतिरस्तु लक्ष्मी नारायणाभ्यां जगतः पितृमाभ्यां। दारिद्र्यदुःखस्थितिदारकाभ्यां दययैव दूरीकृतदुर्गतिभ्यां नित्यं युवाभ्यां नतिरस्तु लक्ष्मी नारायणाभ्यां जगतः पितृमाभ्यां। भक्तव्रजाघोगविदारकाभ्यां स्वीयाशयोद्धूतरजस्तमोभ्यां नित्यं युवाभ्यां नतिरस्तु लक्ष्मी नारायणाभ्यां जगतः पितृमाभ्यां। रक्तोत्पलाभाभवपुरधराभ्यां पद्मारिशङ्खाब्जगदाधराभ्यां नित्यं युवाभ्यां नतिरस्तु लक्ष्मी नारायणाभ्यां जगतः पितृमाभ्याम्। अङ्घ्रिद्वयाभ्यर्चककल्पकाभ्यां मोक्षप्रदप्राक्तनदम्पतीभ्यां नित्यं युवाभ्यां न तिरस्तु लक्ष्मी नारायणाभ्यां जगतः पितृमाभ्याम्। इदं तु यः पठे स्तोत्रं लक्ष्मीनारायणाष्टकम् ऐहिकामुष्मिकसुखं भुक्त्वा स लभते मृतम्। चक्रं विद्यावरघटगदा दर्पणं पद्मयुग्मं दोर्भिर्बिभ्रत्सुरुचिरतनुं मेघविद्युन्निभाभं गाढोत्कण्ठं विवशमनिशं पुण्डरीकाक्षलक्ष्म्योः एकीभूतं वपुरवतु वः पीतकौशेयकान्तं शङ्खचक्रगदा पद्मा कुम्भादर्शाब्जपुस्तकं बिभ्रतं मेघचपला वर्णं लक्ष्मीहरिं भजे। विद्युत्प्रभाश्लिष्टघनोपमानौ शुद्धाशये बिम्बितसुप्रकाशौ चित्ते चिदाभौ कलयामि लक्ष्मी नारायणौ सत्त्वगुणप्रधानौ। लोकोद्भवस्थे मलयेश्वराभ्यां शोकोरुदेन स्थितिनाशकाभ्यां नित्यं युवाभ्यां न तिरस्तु लक्ष्मी नारायणाभ्यां जगतः पितृमाभ्यां सम्पत्सुखानन्दविधायकाभ्यां भक्तावनानारतदीक्षिताभ्यां नित्यं युवाभ्यां न तिरस्तु लक्ष्मी नारायणाभ्यां जगतः पितृमाभ्यां। दृष्टोपकारे गुरुतां च पञ्च विंशावतारान् सरसं दधद्भ्यां नित्यं युवाभ्यां न तिरस्तु लक्ष्मी नारायणाभ्यां जगतः पितृमाभ्यां। क्षीराम्बुराश्यादिविराड्भवाभ्यां नारं सदा पालयितुं पराभ्यां नित्यं युवाभ्यां न तिरस्तु लक्ष्मी नारायणाभ्यां जगतः पितृमाभ्यां। दारिद्र्यदुःखस्थितिदारकाभ्यां दययैव दूरीकृतदुर्गतिभ्यां नित्यं युवाभ्यां न तिरस्तु लक्ष्मी नारायणाभ्यां जगतः पितृमाभ्यां। भक्तव्रजाघोगविदारकाभ्यां स्वीयाशयोद्धूतरजस्तमोभ्यां नित्यं युवाभ्यां न तिरस्तु लक्ष्मी नारायणाभ्यां जगतः पितृमाभ्यां। रक्तोत्पलाभाभवपुरधराभ्यां पद्मारिशङ्खाब्जगदाधराभ्यां नित्यं युवाभ्यां न तिरस्तु लक्ष्मी नारायणाभ्यां जगतः पितृमाभ्यां। अङ्घ्रिद्वयाभ्यर्चककल्पकाभ्यां मोक्षप्रदप्राक्तनदम्पतीभ्यां नित्यं युवाभ्यां न तिरस्तु लक्ष्मी नारायणाभ्यां जगतः पितृमाभ्याम्। इदं तु यः पठे स्तोत्रं लक्ष्मीनारायणाष्टकम् ऐहिकामुष्मिकसुखं भुक्त्वा स लभते मृतम्। चक्रं विद्यावरघटगदा दर्पणं पद्मयुग्मं दोर्भिर्बिभ्रत्सुरुचिरतनुं मेघविद्युन्निभाभं गाढोत्कण्ठं विवशमनिशं पुण्डरीकाक्षलक्ष्म्योः एकीभूतं वपुरवतु वः पीतकौशेयकान्तं शङ्खचक्रगदा पद्मा कुम्भादर्शाब्जपुस्तकं बिभ्रतं मेघचपला वर्णं लक्ष्मीहरिं भजे। विद्युत्प्रभाश्लिष्टघनोपमानौ शुद्धाशये बिम्बितसुप्रकाशौ चित्ते चिदाभौ कलयामि लक्ष्मी नारायणौ सत्त्वगुणप्रधानौ। लोकोद्भवस्थे मलयेश्वराभ्यां शोकोरुदेन स्थितिनाशकाभ्यां नित्यं युवाभ्यां न तिरस्तु लक्ष्मी नारायणाभ्यां जगतः पितृमाभ्यां सम्पत्सुखानन्दविधायकाभ्यां भक्तावनानारतदीक्षिताभ्यां नित्यं युवाभ्यां न तिरस्तु लक्ष्मी नारायणाभ्यां जगतः पितृमाभ्यां। दृष्टोपकारे गुरुतां च पञ्च विंशावतारान् सरसं दधद्भ्यां नित्यं युवाभ्यां न तिरस्तु लक्ष्मी नारायणाभ्यां जगतः पितृमाभ्यां। क्षीराम्बुराश्यादिविराड्भवाभ्यां नारं सदा पालयितुं पराभ्यां नित्यं युवाभ्यां न तिरस्तु लक्ष्मी नारायणाभ्यां जगतः पितृमाभ्यां। दारिद्र्यदुःखस्थितिदारकाभ्यां दययैव दूरीकृतदुर्गतिभ्यां नित्यं युवाभ्यां न तिरस्तु लक्ष्मी नारायणाभ्यां जगतः पितृमाभ्यां। भक्तव्रजाघोगविदारकाभ्यां स्वीयाशयोद्धूतरजस्तमोभ्यां नित्यं युवाभ्यां नतिरस्तु लक्ष्मी नारायणाभ्यां जगतः पितृमाभ्यां रक्तोत्पलाभाभवपुरधराभ्यां पद्मारिशङ्खाब्जगदाधराभ्यां नित्यं युवाभ्यां नतिरस्तु लक्ष्मी नारायणाभ्यां जगतः पितृमाभ्याम् अङ्घ्रिद्वयाभ्यर्चककल्पकाभ्यां मोक्षप्रदप्राक्तनदम्पतीभ्यां नित्यं युवाभ्यां नतिरस्तु लक्ष्मी नारायणाभ्यां जगतः पितृमाभ्याम्। इदं तु यः पठे स्तोत्रं लक्ष्मीनारायणाष्टकम् ऐहिकामुष्मिकसुखं भुक्त्वा स लभते मृतं। चक्रं विद्यावरघटगदा दर्पणं पद्मयुग्मं दोर्भिर्बिभ्रत्सुरुचिरतनुं मेघविद्युन्निभाभं गाढोत्कण्ठं विवशमनिशं पुण्डरीकाक्षलक्ष्म्योः एकीभूतं वपुरवतु वः पीतकौशेयकान्तं शङ्खचक्रगदा पद्मा कुम्भादर्शाब्जपुस्तकं बिभ्रतं मेघचपला वर्णं लक्ष्मीहरिं भजे। विद्युत्प्रभाश्लिष्टघनोपमानौ शुद्धाशये बिम्बितसुप्रकाशौ चित्ते चिदाभौ कलयामि लक्ष्मी नारायणौ सत्त्वगुणप्रधानौ। लोकोद्भवस्थेमलयेश्वराभ्यां शोकोरुदेन स्थितिनाशकाभ्यां नित्यं युवाभ्यां नतिरस्तु लक्ष्मी नारायणाभ्यां जगतः पितृमाभ्यां सम्पत्सुखानन्दविधायकाभ्यां भक्तावनानारतदीक्षिताभ्यां नित्यं युवाभ्यां नतिरस्तु लक्ष्मी नारायणाभ्यां जगतः पितृमाभ्यां दृष्टोपकारे गुरुतां च पञ्च विंशावतारान् सरसं दधद्भ्यां नित्यं युवाभ्यां नतिरस्तु लक्ष्मी नारायणाभ्यां जगतः पितृमाभ्यां क्षीराम्बुराश्यादिविराड्भवाभ्यां नारं सदा पालयितुं पराभ्यां नित्यं युवाभ्यां नतिरस्तु लक्ष्मी नारायणाभ्यां जगतः पितृमाभ्यां दारिद्र्यदुःखस्थितिदारकाभ्यां दययैव दूरीकृतदुर्गतिभ्यां नित्यं युवाभ्यां नतिरस्तु लक्ष्मी नारायणाभ्यां जगतः पितृमाभ्यां भक्तव्रजाघोगविदारकाभ्यां स्वीयाशयोद्धूतरजस्तमोभ्यां नित्यं युवाभ्यां नतिरस्तु लक्ष्मी नारायणाभ्यां जगतः पितृमाभ्यां रक्तोत्पलाभाभवपुरधराभ्यां पद्मारिशङ्खाब्जगदाधराभ्यां नित्यं युवाभ्यां नतिरस्तु लक्ष्मी नारायणाभ्यां जगतः पितृमाभ्याम् अङ्घ्रिद्वयाभ्यर्चककल्पकाभ्यां मोक्षप्रदप्राक्तनदम्पतीभ्यां नित्यं युवाभ्यां नतिरस्तु लक्ष्मी नारायणाभ्यां जगतः पितृमाभ्याम्। इदं तु यः पठे स्तोत्रं लक्ष्मीनारायणाष्टकम् ऐहिकामुष्मिकसुखं भुक्त्वा स लभते मृतं। चक्रं विद्यावरघटगदा दर्पणं पद्मयुग्मं दोर्भिर्बिभ्रत्सुरुचिरतनुं मेघविद्युन्निभाभं गाढोत्कण्ठं विवशमनिशं पुण्डरीकाक्षलक्ष्म्योः एकीभूतं वपुरवतु वः पीतकौशेयकान्तं शङ्खचक्रगदा पद्मा कुम्भादर्शाब्जपुस्तकं बिभ्रतं मेघचपला वर्णं लक्ष्मीहरिं भजे। विद्युत्प्रभाश्लिष्टघनोपमानौ शुद्धाशये बिम्बितसुप्रकाशौ चित्ते चिदाभौ कलयामि लक्ष्मी नारायणौ सत्त्वगुणप्रधानौ। लोकोद्भवस्थेमलयेश्वराभ्यां शोकोरुदेन स्थितिनाशकाभ्यां नित्यं युवाभ्यां नतिरस्तु लक्ष्मी नारायणाभ्यां जगतः पितृमाभ्यां सम्पत्सुखानन्दविधायकाभ्यां भक्तावनानारतदीक्षिताभ्यां नित्यं युवाभ्यां नतिरस्तु लक्ष्मी नारायणाभ्यां जगतः पितृमाभ्यां दृष्टोपकारे गुरुतां च पञ्च विंशावतारान् सरसं दधद्भ्यां नित्यं युवाभ्यां नतिरस्तु लक्ष्मी नारायणाभ्यां जगतः पितृमाभ्यां क्षीराम्बुराश्यादिविराड्भवाभ्यां नारं सदा पालयितुं पराभ्यां नित्यं युवाभ्यां नतिरस्तु लक्ष्मी नारायणाभ्यां जगतः पितृमाभ्यां। दारिद्र्यदुःखस्थितिदारकाभ्यां दययैव दूरीकृतदुर्गतिभ्यां नित्यं युवाभ्यां नतिरस्तु लक्ष्मी। नारायणाभ्यां जगतः पितृमाभ्यां भक्तव्रजाघोगविदारकाभ्यां स्वीयाशयोद्धूतरजस्तमोभ्यां नित्यं युवाभ्यां नतिरस्तु लक्ष्मी। नारायणाभ्यां जगतः पितृमाभ्यां रक्तोत्पलाभाभवपुरधराभ्यां पद्मारिशङ्खाब्जगदाधराभ्यां नित्यं युवाभ्यां नतिरस्तु लक्ष्मी। नारायणाभ्यां जगतः पितृमाभ्यां अङ्घ्रिद्वयाभ्यर्चककल्पकाभ्यां मोक्षप्रदप्राक्तनदम्पतीभ्यां नित्यं युवाभ्यां नतिरस्तु लक्ष्मी। नारायणाभ्यां जगतः पितृमाभ्यां इदं तु यः पठे स्तोत्रं लक्ष्मीनारायणाष्टकम् ऐहिकामुष्मिकसुखं भुक्त्वा स लभते मृतं। चक्रं विद्यावरघटगदा दर्पणं पद्मयुग्मं दोर्भिर्बिभ्रत्सुरुचिरतनुं मेघविद्युन्निभाभं गाढोत्कण्ठं विवशमनिशं पुण्डरीकाक्षलक्ष्म्योः एकीभूतं वपुरवतु वः पीतकौशेयकान्तं शङ्खचक्रगदा पद्मा कुम्भादर्शाब्जपुस्तकं बिभ्रतं मेघचपला वर्णं लक्ष्मीहरिं भजे। विद्युत्प्रभाश्लिष्टघनोपमानौ शुद्धाशये बिम्बितसुप्रकाशौ चित्ते चिदाभौ कलयामि लक्ष्मी। नारायणौ सत्त्वगुणप्रधानौ लोकोद्भवस्थेमलयेश्वराभ्यां शोकोरुदेन स्थितिनाशकाभ्यां नित्यं युवाभ्यां नतिरस्तु लक्ष्मी। नारायणाभ्यां जगतः पितृमाभ्यां सम्पत्सुखानन्दविधायकाभ्यां भक्तावनानारतदीक्षिताभ्यां नित्यं युवाभ्यां नतिरस्तु लक्ष्मी। नारायणाभ्यां जगतः पितृमाभ्यां दृष्टोपकारे गुरुतां च पञ्च विंशावतारान् सरसं दधद्भ्यां नित्यं युवाभ्यां नतिरस्तु लक्ष्मी। नारायणाभ्यां जगतः पितृमाभ्यां क्षीराम्बुराश्यादिविराड्भवाभ्यां नारं सदा पालयितुं पराभ्यां नित्यं युवाभ्यां नतिरस्तु लक्ष्मी। नारायणाभ्यां जगतः पितृमाभ्यां दारिद्र्यदुःखस्थितिदारकाभ्यां दययैव दूरीकृतदुर्गतिभ्यां नित्यं युवाभ्यां नतिरस्तु लक्ष्मी। नारायणाभ्यां जगतः पितृमाभ्यां भक्तव्रजाघोगविदारकाभ्यां स्वीयाशयोद्धूतरजस्तमोभ्यां नित्यं युवाभ्यां नतिरस्तु लक्ष्मी। नारायणाभ्यां जगतः पितृमाभ्यां रक्तोत्पलाभाभवपुरधराभ्यां पद्मारिशङ्खाब्जगदाधराभ्यां नित्यं युवाभ्यां नतिरस्तु लक्ष्मी। नारायणाभ्यां जगतः पितृमाभ्यां अङ्घ्रिद्वयाभ्यर्चककल्पकाभ्यां मोक्षप्रदप्राक्तनदम्पतीभ्यां नित्यं युवाभ्यां नतिरस्तु लक्ष्मी। नारायणाभ्यां जगतः पितृमाभ्यां इदं तु यः पठे स्तोत्रं लक्ष्मीनारायणाष्टकम् ऐहिकामुष्मिकसुखं भुक्त्वा स लभते मृतं। चक्रं विद्यावरघटगदा दर्पणं पद्मयुग्मं दोर्भिर्बिभ्रत्सुरुचिरतनुं मेघविद्युन्निभाभं गाढोत्कण्ठं विवशमनिशं पुण्डरीकाक्षलक्ष्म्योः एकीभूतं वपुरवतु वः पीतकौशेयकान्तं शङ्खचक्रगदा पद्मा कुम्भादर्शाब्जपुस्तकं बिभ्रतं मेघचपला वर्णं लक्ष्मीहरिं भजे। विद्युत्प्रभाश्लिष्टघनोपमानौ शुद्धाशये बिम्बितसुप्रकाशौ चित्ते चिदाभौ कलयामि लक्ष्मी। नारायणौ सत्त्वगुणप्रधानौ लोकोद्भवस्थेमलयेश्वराभ्यां शोकोरुदेन स्थितिनाशकाभ्यां नित्यं युवाभ्यां नतिरस्तु लक्ष्मी। नारायणाभ्यां जगतः पितृमाभ्यां सम्पत्सुखानन्दविधायकाभ्यां भक्तावनानारतदीक्षिताभ्यां नित्यं युवाभ्यां नतिरस्तु लक्ष्मी। नारायणाभ्यां जगतः पितृमाभ्यां दृष्टोपकारे गुरुतां च पञ्च विंशावतारान् सरसं दधद्भ्यां नित्यं युवाभ्यां नतिरस्तु लक्ष्मी। नारायणाभ्यां जगतः पितृमाभ्यां क्षीराम्बुराश्यादिविराड्भवाभ्यां नारं सदा पालयितुं पराभ्यां नित्यं युवाभ्यां नतिरस्तु लक्ष्मी नारायणाभ्यां जगतः पितृमाभ्यां दारिद्र्यदुःखस्थितिदारकाभ्यां दययैव दूरीकृतदुर्गतिभ्यां नित्यं युवाभ्यां नतिरस्तु लक्ष्मी नारायणाभ्यां जगतः पितृमाभ्यां भक्तव्रजाघोगविदारकाभ्यां स्वीयाशयोद्धूतरजस्तमोभ्यां नित्यं युवाभ्यां नतिरस्तु लक्ष्मी नारायणाभ्यां जगतः पितृमाभ्यां रक्तोत्पलाभाभवपुरधराभ्यां पद्मारिशङ्खाब्जगदाधराभ्यां नित्यं युवाभ्यां नतिरस्तु लक्ष्मी नारायणाभ्यां जगतः पितृमाभ्यां अङ्घ्रिद्वयाभ्यर्चककल्पकाभ्यां मोक्षप्रदप्राक्तनदम्पतीभ्यां नित्यं युवाभ्यां नतिरस्तु लक्ष्मी नारायणाभ्यां जगतः पितृमाभ्याम्। इदं तु यः पठे स्तोत्रं लक्ष्मीनारायणाष्टकम् ऐहिकामुष्मिकसुखं भुक्त्वा स लभते मृतं। चक्रं विद्यावरघटगदा दर्पणं पद्मयुग्मं दोर्भिर्बिभ्रत्सुरुचिरतनुं मेघविद्युन्निभाभं गाढोत्कण्ठं विवशमनिशं पुण्डरीकाक्षलक्ष्म्योः एकीभूतं वपुरवतु वः पीतकौशेयकान्तं शङ्खचक्रगदा पद्मा कुम्भादर्शाब्जपुस्तकं बिभ्रतं मेघचपला वर्णं लक्ष्मीहरिं भजे। विद्युत्प्रभाश्लिष्टघनोपमानौ शुद्धाशये बिम्बितसुप्रकाशौ चित्ते चिदाभौ कलयामि लक्ष्मी नारायणौ सत्त्वगुणप्रधानौ। लोकोद्भवस्थे मलयेश्वराभ्यां शोकोरुदेन स्थितिनाशकाभ्यां नित्यं युवाभ्यां नतिरस्तु लक्ष्मी नारायणाभ्यां जगतः पितृमाभ्यां सम्पत्सुखानन्दविधायकाभ्यां भक्तावनानारतदीक्षिताभ्यां नित्यं युवाभ्यां नतिरस्तु लक्ष्मी नारायणाभ्यां जगतः पितृमाभ्यां दृष्टोपकारे गुरुतां च पञ्च विंशावतारान् सरसं दधद्भ्यां नित्यं युवाभ्यां नतिरस्तु लक्ष्मी नारायणाभ्यां जगतः पितृमाभ्यां क्षीराम्बुराश्यादिविराड्भवाभ्यां नारं सदा पालयितुं पराभ्यां नित्यं युवाभ्यां नतिरस्तु लक्ष्मी नारायणाभ्यां जगतः पितृमाभ्यां दारिद्र्यदुःखस्थितिदारकाभ्यां दययैव दूरीकृतदुर्गतिभ्यां नित्यं युवाभ्यां नतिरस्तु लक्ष्मी नारायणाभ्यां जगतः पितृमाभ्यां भक्तव्रजाघोगविदारकाभ्यां स्वीयाशयोद्धूतरजस्तमोभ्यां नित्यं युवाभ्यां नतिरस्तु लक्ष्मी नारायणाभ्यां जगतः पितृमाभ्यां रक्तोत्पलाभाभवपुरधराभ्यां पद्मारिशङ्खाब्जगदाधराभ्यां नित्यं युवाभ्यां नतिरस्तु लक्ष्मी नारायणाभ्यां जगतः पितृमाभ्यां अङ्घ्रिद्वयाभ्यर्चककल्पकाभ्यां मोक्षप्रदप्राक्तनदम्पतीभ्यां नित्यं युवाभ्यां नतिरस्तु लक्ष्मी नारायणाभ्यां जगतः पितृमाभ्याम्। इदं तु यः पठे स्तोत्रं लक्ष्मीनारायणाष्टकम् ऐहिकामुष्मिकसुखं भुक्त्वा स लभते मृतं। चक्रं विद्यावरघटगदा दर्पणं पद्मयुग्मं दोर्भिर्बिभ्रत्सुरुचिरतनुं मेघविद्युन्निभाभं गाढोत्कण्ठं विवशमनिशं पुण्डरीकाक्षलक्ष्म्योः एकीभूतं वपुरवतु वः पीतकौशेयकान्तं शङ्खचक्रगदा पद्मा कुम्भादर्शाब्जपुस्तकं बिभ्रतं मेघचपला वर्णं लक्ष्मीहरिं भजे। विद्युत्प्रभाश्लिष्टघनोपमानौ शुद्धाशये बिम्बितसुप्रकाशौ चित्ते चिदाभौ कलयामि लक्ष्मी नारायणौ सत्त्वगुणप्रधानौ। लोकोद्भवस्थे मलयेश्वराभ्यां शोकोरुदेन स्थितिनाशकाभ्यां नित्यं युवाभ्यां नतिरस्तु लक्ष्मी नारायणाभ्यां जगतः पितृमाभ्यां सम्पत्सुखानन्दविधायकाभ्यां भक्तावनानारतदीक्षिताभ्यां। नित्यं युवाभ्यां नतिरस्तु लक्ष्मी नारायणाभ्यां जगतः पितृमाभ्यां। दृष्टोपकारे गुरुतां च पञ्च विंशावतारान् सरसं दधद्भ्यां। नित्यं युवाभ्यां नतिरस्तु लक्ष्मी नारायणाभ्यां जगतः पितृमाभ्यां। क्षीराम्बुराश्यादिविराड्भवाभ्यां नारं सदा पालयितुं पराभ्यां। नित्यं युवाभ्यां नतिरस्तु लक्ष्मी नारायणाभ्यां जगतः पितृमाभ्यां। दारिद्र्यदुःखस्थितिदारकाभ्यां दययैव दूरीकृतदुर्गतिभ्यां। नित्यं युवाभ्यां नतिरस्तु लक्ष्मी नारायणाभ्यां जगतः पितृमाभ्यां। भक्तव्रजाघोगविदारकाभ्यां स्वीयाशयोद्धूतरजस्तमोभ्यां। नित्यं युवाभ्यां नतिरस्तु लक्ष्मी नारायणाभ्यां जगतः पितृमाभ्यां। रक्तोत्पलाभाभवपुरधराभ्यां पद्मारिशङ्खाब्जगदाधराभ्यां। नित्यं युवाभ्यां नतिरस्तु लक्ष्मी नारायणाभ्यां जगतः पितृमाभ्यां। अङ्घ्रिद्वयाभ्यर्चककल्पकाभ्यां मोक्षप्रदप्राक्तनदम्पतीभ्यां। नित्यं युवाभ्यां नतिरस्तु लक्ष्मी नारायणाभ्यां जगतः पितृमाभ्याम्। इदं तु यः पठे स्तोत्रं लक्ष्मीनारायणाष्टकम् ऐहिकामुष्मिकसुखं भुक्त्वा स लभते मृतम्। चक्रं विद्यावरघटगदा दर्पणं पद्मयुग्मं दोर्भिर्बिभ्रत्सुरुचिरतनुं मेघविद्युन्निभाभं गाढोत्कण्ठं विवशमनिशं पुण्डरीकाक्षलक्ष्म्योः एकीभूतं वपुरवतु वः पीतकौशेयकान्तं शङ्खचक्रगदा पद्मा कुम्भादर्शाब्जपुस्तकं बिभ्रतं मेघचपला वर्णं लक्ष्मीहरिं भजे। विद्युत्प्रभाश्लिष्टघनोपमानौ शुद्धाशयी बिम्बितसुप्रकाशौ चित्ते चिदाभौ कलयामि लक्ष्मी नारायणौ सत्त्वगुणप्रधानौ। लोकोद्भवस्थे मलयेश्वराभ्यां शोकोरुदेन स्थितिनाशकाभ्यां। नित्यं युवाभ्यां नतिरस्तु लक्ष्मी नारायणाभ्यां जगतः पितृमाभ्यां। सम्पत्सुखानन्दविधायकाभ्यां भक्तावनानारतदीक्षिताभ्यां। नित्यं युवाभ्यां नतिरस्तु लक्ष्मी नारायणाभ्यां जगतः पितृमाभ्यां। दृष्टोपकारे गुरुतां च पञ्च विंशावतारान् सरसं दधद्भ्यां। नित्यं युवाभ्यां नतिरस्तु लक्ष्मी नारायणाभ्यां जगतः पितृमाभ्यां। क्षीराम्बुराश्यादिविराड्भवाभ्यां नारं सदा पालयितुं पराभ्यां। नित्यं युवाभ्यां नतिरस्तु लक्ष्मी नारायणाभ्यां जगतः पितृमाभ्यां। दारिद्र्यदुःखस्थितिदारकाभ्यां दययैव दूरीकृतदुर्गतिभ्यां। नित्यं युवाभ्यां नतिरस्तु लक्ष्मी नारायणाभ्यां जगतः पितृमाभ्यां। भक्तव्रजाघोगविदारकाभ्यां स्वीयाशयोद्धूतरजस्तमोभ्यां। नित्यं युवाभ्यां नतिरस्तु लक्ष्मी नारायणाभ्यां जगतः पितृमाभ्यां। रक्तोत्पलाभाभवपुरधराभ्यां पद्मारिशङ्खाब्जगदाधराभ्यां। नित्यं युवाभ्यां नतिरस्तु लक्ष्मी नारायणाभ्यां जगतः पितृमाभ्यां। अङ्घ्रिद्वयाभ्यर्चककल्पकाभ्यां मोक्षप्रदप्राक्तनदम्पतीभ्यां। नित्यं युवाभ्यां नतिरस्तु लक्ष्मी नारायणाभ्यां जगतः पितृमाभ्याम्। इदं तु यः पठे स्तोत्रं लक्ष्मीनारायणाष्टकम् ऐहिकामुष्मिकसुखं भुक्त्वा स लभते मृतम्। श्रीकृष्णकृतं लक्ष्मीनारायणाष्टकस्तोत्रं श्रीलक्ष्मीनारायणार्पणमस्तु। ॐ श्रीलक्ष्मीनारायणाभ्यां नमः।